अथ त्रिसप्ततितमः सर्गः ततो हतान् राक्षसपुङ्गवांस्तान् देवान्तकादिस्त्रिशिरोतिकायान् रक्षोगणास्तत्र स्ते रावणाय त्वरिताः शशंशुः तथता सहसा निशम्य राजा महाबाष्परिप्लुताक्षत्रय भ्रातृवधं घोरं विचित राजा विपुलं प्रद्यौ ततस्तु राजदीक्ष्य दीनम शोकार्णवे परि पुप्लुवानम् रथर्षभो राक्षस राजसूनुस्तमिन्द्रजिद्वाक्यमिदम् बभाषे न तातमोऽहम् परिगन्तुमर्हसे यदेन्द्रजिज्जीवति नैरृतेश नेन्द्रारिवाणा विहतो हि कश्चित समरे बिपातुं पश्यद्य रामं सह लक्ष्मणेना मदबाण निर्भिन्न बिखीर्ण देहं गतायुषं भूमि शयानम शीतैहीशरै राचित इमां प्रतिज्ञां शृणु शक्रशत्रोः सुनिश्चितां पौरुषदैव युक्ताम् इमां प्रतिज्ञां शृणु शक्रशत्रोः सुनिश्चितां पौरुषदैव युक्ताम् अद्यैव रामं सह सन्तर्पयिष्यामि शरैरमोघैः अद्यैन्द्रवै वश्वतविष्णुरुद्रा साध्याश्च वैश्वानरचन्द्रसूर्याः द्रक्ष्यन्ति मे विक्रममप्रमेयम् विष्णोरिवोऽग्रम् बलियज्ञवाटे स एवमुक्त्वा त्रिदशेन्द्रशत्रु रापृच्छ्य राजानमदीनसत्त्वः समारुरोहानिलतुल्यवेगम् रथम् खरश्रेष्ठसमाधियुक्तम् समास्थाय महातेजा रथम् हरिरथोपमम् जगामसहसा तत्र यत्र युद्धमरिन्दमः महा। तम् प्रस्थितम् महात्मान मनुजग्मुर्महाबलाः सम्हर्षमाणा बहवो धनुःप्रवरपाणयः गजस्कन्धगताः केचित, केचित् केचित् परमबाजिभि व्याघ्रवृश्चिकमार्जार खरोष्ट्रैश्च भुजङ्गमैः बराहैश्वापदैः सिंहैर्जम्बुकैः पर्वतोपमैः काकहंसमयूरैश्च राक्षसा भीमविक्रमाः प्राशपट्टिष निस्त्रैष परश्वधगदाधराः भुषुण्डिमुद्गरा यष्टि शतघ्नी परिघायुधाः सङ्खनिनदैः पूर्णैर्भेरीणाम् चापि निःस्वनैः जगाम त्रिदशेन्द्रारि राजिम्बेजेन वीर्यवान् सशङ्खशशिवर्णेन क्षत्रेण रिपुसूदन रराजप्रतिपूर्णेन नभश्चन्द्रमसा यथा बीज्यमानस्ततो वीरो हैमैरहेमविभूषणः चारुचामरमुख्यैश्च मुख्यः सर्वधनुष्मता स तु दृष्ट्वा विनिर्यान्तम् बलेन महतावृतम् राक्षसाधिपतिः श्रीमान् रावणः पुत्रमब्रवीत् त्वम् अप्रतिरथः पुत्र त्वया वै वासवोजितः कंपुनर्माषं धृश्यं निह निश्यसी राघव तथोक्त राक्षसेन्द्रेण प्रत्यगृमि ततस्विंद्रजितालंका सूर्य प्रतिमतेजस रेण गौरिवार्केण भास्वता साप्य महातेजा युद्धभूमिमरिन्दमः महा। स्थापयामास रक्षांसि रथम् प्रति समन्ततः ततस्तु हुतभोक्तारम् हुतभुक्सदृशप्रभः जुहुवे राक्षसश्रेष्ठो विधिवन्मन्त्रसत्तमैः सौहविर्लाजसत्कारैर्माल्यगन्धपुरस्कृतैः जुह्वे पावकम् तत्र राक्षसेन्द्रः प्रतापवान् शस्त्राणि शरपत्राणि समिधोऽथ विभीतकाः लोहितानि च बासांसि श्रुवम् कार्ष्णाय तथा स तत्राग्निम् समास्तीर्य क्षरपत्रैः सतोमरैः छागस्य कृष्णवर्णस्य गलम् जग्राह जीवतः सकृदेव समिद्धस्य विधूमस्य महार्चिषः बभूवुस्तानि लिङ्गानि विजयम् यान्यदर्शयन् प्रदक्षिणावर्तशिखस्तप्तकाञ्चनसन्निभः हविस्तत्प्रतिजग्राह पावकः स्वयमुत्थितः सोऽस्त्रमाहारयामास ब्राह्ममस्त्र विशारदः धनुश्चात्मरथम् चैव सर्वम् तत्राभ्यमन्त्रयत् तस्मिन्नाहूयमानेस्त्रे हूयमाने च पावके सारकग्रहेन्दुनक्षत्रम् वितत्रासनहस्तलम् स पावकम् पावकदीप्ततेजा हुत्वा महेन्द्रप्रतिमप्रभावः स चापबाणासि रथाश्वसूतः खेन्तर्दधेत्मानमचिन्त्य वीर्यः ततोऽहयरथाकीर्णम् पताका ध्वजशोभितम् निर्ययौ राक्षसबलम् नर्दमानम् युयुत्सया ते शरैर्बहुभिश्चिद्रैस्तीक्ष्ण वेगैरलङ्कृतैः तोमरैरङ्कुशैश्चापि वानराञ्जघ्नुराहवे रावणिस्तु निरीक्ष्य निषाचरान् कृष्टाभवंतो युध्यंदु वानरानाम जिगानसया ततस्ते सर्वे गर्जन्तो जयकांक्षिना अभ्यावर्षनस्तो गोरम वानरान्शर वृष्टि भी सतुनाली गनाराजयर रक्षोभिः संवृता सङ्ख्ये बनरान्विचकर्षः ते बध्यमानाः समरे वानराः पादपायुधाः अभ्यवर्षन्त सहसा रावणीम् शैलपादपैः इन्द्रजित्तु तदा क्रुद्धो महातेजा महाबलः बानराणाम् शरीराणि व्यधमत् रावणात्मजः शरेणैकेन च हरीन् नव पञ्च च सप्त च बिभेदसमरे क्रुद्धो राक्षसान् सम्प्रहर्षयन् स शरैः सूर्यसङ्काशैः शातकुम्भविभूषणैः समरे वीरा प्रममाथ सुदुर्जयः ते भिन्नगात्राः समरे वानराः शरपीडिताः पे दुर्मथितसङ्कल्पाः सुरैरिव महासुराः ते तपन्तमिवादित्यम् घोरैर्बाणगहस्तिभिः अभ्यधावंत संक्रुद्धा संयुगे वानर ततस्तु वानरा सर्वे भिन्न देहा विचेतस व्यथिता विद्रवंति रुधिरेण समुक्षिता रामस्यार्थे पराक्रम्य वानरास्त्यक्त नर्दन्तस्ते निवृत्तास्तु समरे सशिलायुधाः ते द्रुमैः पर्वताग्रैश्च शिलाभिश्च प्लवङ्गमाः अभ्यवर्षन्तसमरे रावणिम् समवस्थिताः तम् द्रुमाणाम् शिलानाम् च वर्षम् प्राणहरम् महत् व्यपोहत महातेजा रावणिः समितिञ्जयः ततः पावकसङ्काशैः शरैराशिविशोपमैः वानराणामनीकानि बिभेदसमरे प्रभुः अष्टादशशरैस्तीक्ष्णैः विध्वा गन्धमादनम् बिव्याध नभभिश्चैव नलम् दूरादवस्थितम् सप्तभिस्तु महावीर्यो मैन्दम् मर्मबिदारणैः पञ्चभिर्विशिखैश्चैव गजम् बिव्याधसंयुगे जाम्बवन्तम् तु नीलम् त्रिंशद्भिरेव च सुग्रीव मृषभम् चैव सोऽङ्गतम् द्विविधम् तथा घोरैर्दत्तवरैस्तीक्ष्णैर्निष्प्राणानकरोत्तदा अन्यानपि तथा अन्यान मुख्यान् वानरान् बहुभिः शरैः अर्दया मासङ्क्रुद्ध कालाग्निरिव मूर्च्छिता सा सूर्यसंकाशै सूर्यसङ्काशैः सुमुक्तैः शीघ्रगामिभिः वानराणामनीकानि निर्ममन्थमहारणे आकुलाम् बानरीम् सेनाम् शरजालेन पीडिताम् हृष्टः स परया प्रीत्य ददर्श पुनरेव महातेजा राक्षसेन्द्रात्मजो बले संसृज्य बाणवर्षम् च शस्त्रवर्षम् च दारुणम् ममर्दवानरानीकम् परितस्मिन्द्रजिद्बले स्वसैन्यमुत्सृज्य समेत्यतूर्णम् महाहवे वानरवाहिनीषु अदृश्यमानः शरजालमुग्रम् बवर्षनीलाम्बुधरो यथाम्बू ते शक्रजिद्बाणविशीर्णदेहा मायाहता हता विश्वरमुन्नदन्तः रणे निपेतुर्हरयोद्रिकल्पा यथेन्द्रवज्राभिहता नगेन्द्राः ते केवलम् सन्ददृशुषिताग्रान् बाणान् रणे वा मायाविगूढम् च सुरेन्द्रशत्रुम् न चात्र तम् राक्षसमप्यपश्यन् ततः सरक्षोऽधिपतिर्महात्मा सर्वादिशो बाणगणैः शिताग्रैः प्रच्छादयामासरविप्रकाशैर् विदारयामा च वानरेन्द्रान् सशूलनिस्त्रिंश परश्वधानि व्याविद्धदीप्तानलसप्रभाणि स प्लवगेन्द्रसैन्ये ततोज्ज्वलनसङ्काशैर्बाणैर्वानरयूथपाः ताडिताः शक्रजिद्बाणैः बाणैः प्रफुल्ला इव किंशुकाः तेऽन्योन्यमभिसर्पन्तो निनदन्तश्च विस्वरम् राक्षसेन्द्रास्त्रनिर्भिन्ना निपेतुर्वानरर्षभाः उदीक्षमाणा गगनौ केचिन्नेत्रेषु ताडिताः शरैर्विभुषुरन्योन्यम् पेतुश्च जगतीतले हनुमन्तम् च सुग्रीव मङ्गदम् गन्धमादनम् जाम्बवन्तम् सुषेणम् च वेगदर्शिनमेव च मैन्दम् च द्विविधम् नीलम् गवाक्षम् गवयम् तदा केसरिम् हरिलोमानम् विद्युद्दष्ट्रम् च वानरम् सूर्याननम् ज्योतिर्मुखम् तथा दधिमुखम् हरिम् पावकाक्षम् नलम् चैव कुमुदम् चैव वानरम् प्रासैः शूलैः शितैर्बाणैर् इन्द्रजिन्मन्त्रसंहितैः बिव्याधहरिशार्दूलान् सर्वांस्तान् राक्षसोत्तमः स वै गदाभिर्हर्यूथमुख्यान् निर्भिद्यबाणैस्तपनीयवर्णैः ववर्षरामम् सरवृष्टिजालैः सलक्ष्मणम् भास्करश्मिकल्पैः सबाणवर्षैरभिवृष्यमाणो धारा पादानिवता न चिन्त्य समीक्षमाणः परमाद्भुतश्री रामस्तदा लक्ष्मणमित्युवाच असौ पुनर्लक्ष्मणराक्षसेन्द्रो ब्रह्मास्त्रमाश्रित्य सुरेन्द्रशत्रुः निपातयित्वा हरिसैन्यमस्मान् शितैशरैरर्दयति स्वयम्भुवा दत्तवरो महात्मा समाहितोऽन्तर्हितभीमकाय कथम् नु शक्यो युधि देहो निहन्तु मन्ये स्वयम्भूर्भगवान् चिन्त्य तस्यैतदस्त्रम् प्रभवश्च योऽस्य बाणावपातम् त्वमिहाद्य धीमन् मया सहाभ्यग्रमनासह स्वच्छादयत्येष सर्वादिशा सायकवृष्टिजालैः एतत्स <ETACCHA> सर्वम् पतिताग्र्यशूरम् न भ्राजते वा नरराजसैन्यम् आवाम् तु दृष्ट्वा पतितौ विसङ्ग्यौ निवृत्तयुद्धौ हतहर्षरोषौ ध्रुवम् प्रवेक्ष्यत्यमरारिवास मसौ समासाद्यरणाग्र्यलक्ष्मीम् ततस्तुताविन्द्रजितोऽस्त्रजालैर्बभूवतुस्तत्र तदा विशस्तौ स चापि तत्र विषादयित्वा ततस्तदा वानरसैन्यमेवम् रामम् च सङ्ख्ये सह लक्ष्मणेन विषादयित्वा सहसा विवेश कुरीम् दशग्रीवभुजाभिगुप्ताम् संस्तूयमानः स तु यातु धानैः पित्रे च सर्वम् हषितोऽभ्युवाच इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये युद्धकाण्डे त्रिसप्ततितमः सर्गः